श्रीमद्भागवतं षष्ठस्कन्धः अद अष्टमोऽध्यायः नारायणकवचं 13வது श्लोकम्। जलेषु मां रक्षतु मत्स्यमूर्तिः यादोगनेभ्यो वरुणस्य पाशात् स्थलेषु मायावडुभामनोऽव्यात् त्रिविक्रमकेवदु विश्वरूपः दुर्गेष्वडव्याजिमुखादिषु प्रभुः हायान् ऋशृङ्गो असुरयूथपादिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपदं च गर्भाः रक्षद्वशौ माध्वनि यज्ञकल्पः स्वदंश्च योन्नीदतरो वरागः रामोऽत्रिकूटेष्वदविभ्रभाषे स लक्ष्मणोऽव्यात् भरदाग्रजोष्मान् मामुक्रधर्मादखिलात् प्रमादान् नारायणः पादु नरच्चहासात् तत्तगद्वयोगादत योगनाथ भायात् कुनेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवात् दयशीर्षा मां परिदेवहेलनात् देवर्षिवर्य पुरुषार्चनाधरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्त्रिर्भगवान् पार्थवध्यात् द्वन्द्वाद्भयात् ऋषभो निर्जितात्मा यज्ञच्च लोकादवधाञ्जनान्धात् बलोगनात् क्रोधवशादहीन्द्रः वैभायनो भगवान् अप्रबोधात् बुद्धस्तु भागण्डगनात् प्रमादात् कल्की कले कालमलात् प्रभातो धर्मावणायोरुक्तावतारः मां केशवो गतया भ्रातारभ्यात् गोविन्द आशङ्कवमात्तवेणुः नारायण भ्राग्नबुधात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः देवो पराग्ने मधुहोत्रधन्वा सायं त्रिधामावतु माधवो माम्।